इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। जनतादल यूनाइटेड दलस्य प्रमुखः नीतीशकुमारः अद्य प्रातः दशमवारं बिहारस्य मुख्यमन्त्रिरूपेण शपथग्रहणं कृतवान्। सर्वोच्चन्यायालयेन अद्य निर्णयः प्रदत्तः यत् विधेयकेषु अनुमतिं प्रदातुं राष्ट्रपति राज्यपालयोः निर्णये न्यायालयः कस्यापि समयसीमायाः निर्धारणं न कर्तुं शक्नोति। प्रवर्तननिदेशालयेन ब्रिटेन देशस्य शस्त्रपरामर्शदेन संजय भण्डारी इत्यनेन सह सम्बद्धस्य धनशोधनप्रकरणे व्यापारिणः रॉबर्ट वाड्रा इत्यस्य विरुद्धम् आरोपपत्रं पञ्जीकृतम्। भारतेन 24,द्विसहस्रपञ्चविंशत्यधिकद्विसहस्रतमवर्षे 54,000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 ,0
महोत्सवस्य 25+2000तमवर्षस्य 56तमं संस्करणम् अद्य गोवानगरे समारब्धम्। अपि च ग्रेटर नोएडायाम् आयोजिते विश्व मुष्टामुष्टि चषक स्पर्धायाः निर्णायकद्वन्द्वे भारतीय मुष्टामुष्टि क्रीडिकाः 4 स्वर्णपदकानि समर्जितवानि। अथ वार्ताः विस्तरेण। जनतादल यूनाइटेड दलस्य प्रमुखः नीतीशकुमारः अद्य प्रातः 10मं वारं बिहारस्य मुख्यमन्त्रिरूपेण शपथग्रहणं कृतवान्। I, Nitish Kumar, do solemnly affirm that I will bear true faith and allegiance to the Constitution of India as by law established. I will uphold the sovereignty and integrity of India. I will discharge my duties as the Chief Minister of the State of Bihar faithfully and to the best of my conscience. And I will do justice to all manner of people without fear or favour, affection or ill will, in accordance with the Constitution and the law. शुद्ध अंतःकरण से निर्वहन करूंगा। बिहारस्य राज्यपालः आरिफ मोहम्मद खानः नीतीशकुमारं पदस्य गोपनीयतायाः च शपथग्रहणं कारितवान्। शपथग्रहणसमारोहः पटनानगरस्य ऐतिहासिके गान्धीमैदानक्षेत्रे अभवत्। अस्मिन् अवसरे प्रधानमन्त्री नरेन्द्र मोदी, केन्द्रीय मन्त्री अमित शाहः, जेपी नड्डा, चिराग पासवानः, एनडीए दलस्य अन्येऽपि नैके प्रमुखाः नेतारः उपस्थिताः आसन्। नूतने बिहार सर्वकारे मुख्यमन्त्रिणा नीतीशकुमारेण सह आहत्य 27 मन्त्रिणः अपि मन्त्रिपदस्य शपथग्रहणं कृतवन्तः। सम्राट चौधरी, विजय कुमार सिन्हा, दिलीप जायसवालः, मंगल पाण्डे, नितिन नवीनः, रामकृपाल यादवं च समेत्य नैके भाजपेति दलस्य नेतारः नीतीशकुमारस्य मन्त्रिमण्डले मन्त्रिरूपेण शपथं स्वीकृतवन्तः। तत्रैव जनतादल यूनाइटेड दलस्य लेशे सिंहः, श्रवण कुमारः, विजेन्द्र प्रसाद यादवः, जमा शेखः, अशोक चौधरी च मन्त्रिरूपेण शपथग्रहणं स्वीकृतवन्तः। अवधेयं यत् सद्यैव आयोजिते बिहार विधानसभायाः निर्वाचने एनडीए दलेन 2,200 आसनानि प्राप्य विजयं प्राप्तम्। एनडीए गठबन्धने भाजपेति दलेन 89 विधानसभासनानि, जेडीयू दलेन 85 आसनानि, एलजेपी रामविलास दलेन 29 विधानसभासनानि, हिन्दुस्तानी आवाम मोर्चा दलेन विधानसभासनानि, राष्ट्रिय लोकमोर्चा दलेन अपि अस्मिन् निर्वाचने विजयं प्राप्तम्। विपक्षस्य महागठबन्धनेन निर्वाचने केवलं 35 विधानसभासनानि एव समर्जितानि। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य बिहार राज्यस्य मुख्यमन्त्रिरूपेण शपथग्रहणार्थं नीतीशकुमारम् अभिनन्दितम्। सामाजिकान्तर्जालीय सन्देशे प्रधानमन्त्री अवदत् यत् श्रीकुमारः एकः अनुभवयुतः प्रशासकः अस्ति, तथा च नूतन कार्यकालस्य सफलतायाः कामनाम् अपि अकरोत्। सः सम्राट चौधरी तथा विजय कुमार सिन्हा इत्येतौ उपमुख्यमन्त्रिणौ अपि अभिनन्दितवान्। श्रीमोदी बिहार सर्वकारस्य नवनियुक्तेभ्यः मन्त्रिभ्यः अपि शुभाशयाः प्रदत्तवान्। एतत् दलं राज्यं नूतन औन्नत्यं प्रति नेतुं सज्जं, समर्थं, समर्पितं च अस्तीति उक्तवान्। सर्वोच्चन्यायालयेन अद्य निर्णयः प्रदत्तः यत् संविधानस्य अनुच्छेदः
200 इत्येतयोः अन्तर्गतं विधेयकेषु अनुमतिं प्रदातुं राष्ट्रपति राज्यपालयोः निर्णये न्यायालयः कस्यापि समयसीमायाः निर्धारणं न कर्तुं शक्नोति इति। मुख्यन्यायाधीशस्य BR गवई वर्यस्य नेतृत्वे 5 न्यायाधीशानां संविधानपीठेन सर्वसम्मत्या अभिनिर्णीतम्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रवर्तन निदेशालयेन ब्रिटेन देशस्य शस्त्रपरामर्शदेन संजय भण्डारी इत्यनेन सह सम्बद्धस्य धनशोधन प्रकरणे व्यापारिणः रॉबर्ट वाड्रा इत्यस्य विरुद्धम् आरोपपत्रं पञ्जीकृतमस्ति। आधिकारिकस्रोतानानुसारम् अभियोजनपक्षस्य परिवादः धनशोधन निवारण अधिनियमस्य विशेष न्यायालयस्य समक्षं प्रदत्तः अस्ति। वाड्रा इत्यस्य विरुद्धम् एतत् द्वितीयं धनशोधनस्य आरोपपत्रं वर्तते। भारतेन 24,200-25,200 तमवर्षे 54,000,000 रक्षोत्पादनम् अभिलिखितम्। रक्षानिर्यातः अपि 24,200-25,200 तमवर्षे 22,600,323,000,000 अभिलिखितम्। यत् 14,200 तमे वर्षे 1,000 कोटि रूप्यकाणि यावत् न्यूनम् अस्ति। प्रधानमन्त्री नरेन्द्र मोदी नवम्बर मासस्य 30 दिनाङ्के स्वीये मन की बात इत्येतस्मिन् कार्यक्रमे देशविदेशयोः जनैः साकं विचारविनिमयं करिष्यति। मन की बात इत्यस्य मासिक कार्यक्रमस्य इदं 28,100तमं संस्करणं भविष्यति। जनाः निजविचारान् अस्य मासस्य दिनाङ्कं यावत् नरेन्द्र मोदी चलदूरभाषीय तन्त्रांशयोः प्रेषयितुं शक्नुवन्ति। प्रधानमन्त्री नरेन्द्र मोदी सोमवासरे जोहान्सबर्ग नगरे G20 शिखर सम्मेलने भागग्रहणाय दक्षिण अफ्रीका देशस्य 3 यात्रायां भविष्यति। अद्य नवदिल्ल्यां वार्ताहरान् सम्बोधयन् विदेश मन्त्रालयस्य आर्थिक सम्बन्धस्य सचिवः सुधाकर दलेला इत्येषः अवदत् यत् 16,200 तमे वर्षे द्वैपाक्षिक यात्रायाः अनन्तरं 18,200 तमे वर्षे 23,200 तमे वर्षे च ब्रिक्स शिखर सम्मेलने भागग्रहणानन्तरं दक्षिणाफ्रिकादेशं प्रति प्रधानमन्त्रिणः एतत् चतुर्थम् आधिकारिक यात्रा भविष्यति। श्रीदलेला अवदत् यत् एतत् प्रथमं G20 शिखर सम्मेलनम् अस्ति यत् अफ्रीकायाः भूमौ भविष्यति, तथा च तस्मिन् सन्दर्भे अफ्रीकादेशस्य विकासस्य विषयेषु चर्चा भविष्यति। सः अवदत् यत् G20 शिखर सम्मेलनानन्तरं प्रधानमन्त्री भारत, ब्राजील, दक्षिण अफ्रीका IBSA नेतॄणाम् उपवेशनेऽपि भागं ग्रहीष्यति। राष्ट्रपतिः द्रौपदी मुर्मु वर्या उक्तवती यत् जनजातीय समुदायानां विकासः राष्ट्रस्य विकासः च परस्परं पूरकौ स्तः। जनजातीय गौरव दिवसस्यावसरे अद्य छत्तीसगढ़स्य अंबिकापुरे आयोजिते कार्यक्रमे सम्बोधयन्ती राष्ट्रपतिः अवदत् यत् जनजातीय समुदायानां योगदानं भारतस्य इतिहासे गौरवपूर्णम् अध्यायं कल्पयति। सा उक्तवती यत् जनजातीय संस्कृतिः अस्माकं परम्परा परिचयः च अस्ति, यस्य संरक्षणम् अस्माकं कर्तव्यम् अस्ति। छत्तीसगढ़ में लगभग 1/3 जनसंख्या जनजातीय समुदाय की है। राज्य एवं देश का विकास और जनजातीय समाज का विकास एक दूसरे के पूरक है। जनजातीय समुदाय का योगदान भारत के इतिहास का गौरवशाली अध्याय है। भारत लोकतंत्र की जननी है। भारतस्य अन्ताराष्ट्रिय चलच्चित्र महोत्सवस्य IFFI 2025 इत्यस्य 56तमं संस्करणम् अद्य गोवानगरे समारब्धम्। चलच्चित्रस्य 8-दिवसीयः महोत्सवः अस्य मासस्य 28 दिनाङ्कपर्यन्तं प्रचलिष्यति। अपि च ग्रेटर नोएडायाम् आयोजिते विश्व मुष्टामुष्टि चषक स्पर्धायां निर्णायकद्वन्द्वे भारतीय मुष्टामुष्टि क्रीडिकाः 4 स्वर्णपदकानि समर्जितानि। इति वार्ताः।